श्रीः विवेकचूडामणिः सर्ववेदान्तसिद्धान्त गोचरं तमगोचरं गोविन्दं परमानन्दं मद्गुरुं प्रणतोऽस्म्यहम्। जन्तूनां नरजन्मदुर्लभमतः पुंस्त्वं ततो विप्रता तस्माद्वैदिकधर्ममार्गपरता विद्वत्त्वमस्मात् परम्। आत्मानात्मविवेचनं स्वनुभवो ब्रह्मात्मना संस्थितिर्मुक्तिर्नो शतकोटिजन्मसु कृतैः पुण्यैर्विना लभ्यते। दुर्लभं त्रयमेवैतत् देवानुग्रहेतुकं मनुष्यत्वं मुमुक्षुत्वं महापुरुषसंश्रयः। लब्ध्वा कथञ्चिन्नरजन्म दुर्लभं तत्रापि पुंस्त्वं श्रुतिपारदर्शनं यस्वात्ममुक्त्यै नयते तमूढधीः स आत्मः स्वं विनिहन्त्य सद्गृहात्। इतः कोऽन्वस्ति मूढात्मा यस्तु स्वार्थे प्रमाद्यते दुर्लभं मानुषं देहं प्राप्य तत्रापि पौरुषम्। पठन्तु शास्त्राणि यजन्तु देवान् कुर्वन्तु कर्माणि भजन्तु देवताः आत्मैक्यबोधेन विना विमुक्तिर्न सिद्ध्यति ब्रह्मशतान्तरेऽपि। अमृतत्वस्य नाशास्ति भित्तेनेत्ये बहिश्रुतिः ब्रवीति कर्मणो मुक्तेर्हेतुत्वं स्फुटं यतः। अतो विमुक्त्यै प्रयतेत विद्वान् सन्न्यस्तबाह्यार्थसुखस्पृहः सन् सन्तं महान्तं समुपेत्य देशिकं तेनोपदिष्टार्थसमाहितात्मा। उद्धरेदात्मनात्मानौ मग्नं संसारवारिधौ योगारूढत्वमासाद्य सम्यक् दर्शननिष्ठया। सन्न्यस्य सर्वकर्माणि भवबन्धविमुक्तये यत्यतां पण्डितैर्धीरैरात्माभ्यास उपस्थितैः। चित्तस्य शुद्धये कर्म न तु वस्तूपलब्धये वस्तुसिद्धिर्विचारेण न किञ्चित् कर्मकोटिभिः। सम्यग् विचारतः सिद्धा रज्जुतत्त्वावधारणा भ्रान्त्योदितमहासर्प भवदुःखविनाशिनी। अर्थस्य निश्चयो दृष्टो विचारेण हितोक्तितः न स्नानेन न दानेन प्राणायामशतेन वा। अधिकारिणमाशास्ते फलसिद्धिर्विशेषतः उपायादेशकालाद्याः सन्त्यस्मिन् सहकारिणः। अतो विचारः कर्तव्यो जिज्ञासोरात्मवस्तुनः समासाद्यतया सिन्धुं गुरुं ब्रह्मविदुत्तमम्। मेधावी पुरुषो विद्वानूहापोह विचक्षणः अधिकार्यात्मविद्याया मुक्तलक्षणलक्षितः। विवेकिनो विरक्तस्य समाधिगुणशालिनः मुमुक्षोरेव हि ब्रह्म जिज्ञासा योग्यता मता। साधनान्यत्र चत्वारि
कथितानि मनीषिभिः येषु सत्स्वेव सन्निष्ठा यदभावेन सिद्ध्यति। आदौ नित्यानित्यवस्तु विवेकः परिगण्यते इहामुत्र फलभोग विरागस्तदनन्तरम्। शमादिषट्कसम्पत्तिर्मुमुक्षत्वमिति स्फुटम् ब्रह्म सत्यं जगन्मिथ्येत्येवं रूपो विनिश्चयः। सोऽयं नित्यानित्यवस्तु विवेकः समुदाहृतः तद्वैराग्यं जुगुप्सा च दर्शनश्रवणादिभिः। देहादिब्रह्मपर्यन्ते ह्यनित्ये भोग्यवस्तुनि विरज्य विषयभ्राता दोषदृष्ट्या मुहुर्मुहुः। स्वलक्ष्ये नियतावस्था मनसः शम उच्यते विषयेभ्यः परावर्त्य स्थापनं स्वस्वगोलके। उभयेषामिन्द्रियाणां सदमः परिकीर्तितः बाह्यानालम्बनं वृत्ते रेषोपरतिरुत्तमा। सहनं सर्वदुःखानामप्रतीकारपूर्वकं चिन्ताविलापरहितं सा तितिक्षा निगद्यते। शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणा सा श्रद्धा कथिता सद्भिर्यया वस्तुपलभ्यते। सम्यगास्थापनं बुद्धेः शुद्धे ब्रह्मणि सर्वदा तत्समाधानमित्युक्तं न तु चित्तस्य लालनम्। अहङ्कारादिदेहान्तान् बन्धानज्ञानकल्पितान् स्वस्वरूपावबोधेन मोक्तुमिच्छा मुमुक्षुता। मन्दमध्यमरूपापि वैराग्येण शमादिना प्रसादेन गुरोः सेयं प्रवृद्धा सूयते फलम्। वैराग्यं च मुमुक्षुत्वं तीव्रं यस्य न विद्यते तस्मिन्नेवार्थवन्तः स्युः फलवन्तः शमादयः। एतयोर्मन्दता यत्र विरक्तत्वमुमुक्षयोः मरौ सलिलवत्तत्र शमादेर्भानमात्रता। मोक्षकारणसामग्र्यां भक्तिरेव गरीयसी स्वस्वरूपानुसन्धानं भक्तिरित्यभिधीयते। स्वात्मतत्त्वानुसन्धानं भक्तिरित्यपरे जगुः उक्तसाधनसम्पन्नस्तत्त्वजिज्ञासुरात्मनः। उपसीदेद्गुरुं प्राज्ञं यस्माद्बन्धविमोक्षणं श्रोत्रियो ब्रजिनो कामहतो यो ब्रह्मवित्तमः। ब्रह्मण्युपरतः शान्तो निरिन्धन इवानलः अहेतुकदया सिन्धुर्बन्धुरानमतां सताम्। तमाराध्य गुरुं भक्त्या प्रौह प्रश्रयसेवनैः प्रसन्नं तमनुप्राप्य पृच्छेद्ज्ञातव्यमात्मनः। स्वामिन्नमस्ते नतलोकबन्धो कारुण्यसिन्धो पतितं भवाब्धौ मामुद्धरात्मीयकटाक्षदृष्ट्या ऋज्वादिकारुण्यसुधाभिवृष्ट्या। दुर्वारसंसारदवाग्नितप्तं दोधूयमानं दुरदृष्टवातैः
भीतं प्रपन्नं परिपाहि मृत्योः शरण्यमन्यं यदहं न जाने शान्तामहान्तो निवसन्ति सन्तो वसन्तवल्लोकहितं चरन्तः तीर्णाः स्वयं भीमभवार्णवं जना न हेतुनान्यानपि तारयन्तः अयं स्वभावः स्वत एव यत्पर श्रमापरोदप्रवणं महात्मनाम् सुधांशुरेश स्वयमर्ककर्कश प्रभाभितप्तामवति क्षितिं किल ब्रह्मानन्दरसानुभूतिकलितैः पूतैषु शीतैः सितैर्युष्मद्वाक्कलशोज्झितैः श्रुतिसुखैर्वाक्यामृतैः सेचय सन्तप्तं भवदाबदावदहनज्वालाभिरेनं प्रभो धन्यास्ते भवदीक्षणक्षणगतेः पात्रीकृताः स्वीकृताः कथं तरेयं भवसिन्धुमेतं का वा गतिर्मे कथमोऽस्त्युपायः जाने न किञ्चित् कृपयाव मां प्रभो संसारदुःखक्षतिमातनुष्व तथा वदन्तं शरणागतं स्वं संसारदावानलतापतप्तं निरीक्ष्य कारुण्यरसार्द्रदृष्ट्या दद्यादभीतिं सहसा महात्मा विद्वान् स तस्मा उपसत्तिमीयुषे मुमुक्षवे साधु यथोक्तकारिणे प्रशान्तचित्ताय शमान्विताय तत्त्वोपदेशं कृपयैव कुर्यात् मा भैष्टविद्वंस्तव नास्त्यपायः संसारसिन्धोस्तरणेऽस्त्युपायः येनैव यातायतयोऽस्य पारं तवेव मार्गं तव निर्दिशामि अस्त्युपायो महान् कश्चित् संसारभयनाशनः तेन तीर्त्वा भवाम्भोधिं परमानन्दमाप्स्यसि वेदान्तार्थविचारेण जायते ज्ञानमुत्तमं तेनात्यन्तिकसंसार दुःखनाशो भवत्यलम् श्रद्धाभक्तिध्यानयोगान्मुमुक्षोर्मुक्तेर्हेतून् साक्षाच्छ्रुतेर्गीः यो वा एतेष्वेव तिष्ठत्यमुष्य मोक्षो विद्याकल्पिताद्देहबन्धात् अज्ञानयोगात् परमात्मनस्तव यनात्मबन्धस्तत एव संश्रुतिः तयोर्विवेकोदितबोधवह्नि रज्ञानकार्यं प्रदहेत् समूलम् शिष्य उवाच कृपया श्रूयतां स्वामिन् प्रश्नोऽयं क्रियते मया यदुत्तरमहं श्रुत्वा कृतार्थस्यां भवन्मुखात् को नाम बन्धः कथमेष आगतः कथं प्रतिष्ठास्य कथं विमोक्षः को सावनात्मा परमः क आत्मा तयोर्विवेकः कथमेतदुच्यताम् श्रीगुरुरुवाच धन्योऽसि कृतकृत्योऽसि पावितं ते कुलं त्वया यदविद्याबन्धमुक्त्या ब्रह्मी भवितुमिच्छसि ऋणमोचनकर्तारः
पितुः सन्ति सुतादयः बन्धमोचनकर्ता तु स्वस्मादन्यो न कश्चन मस्तकन्यस्तभारादेर्दुःखमन्यैर्निवार्यते क्षुधादिकृतदुःखं तु विना स्वेन न केनचित् पथ्यमौषधसेवा च क्रियते येन रोगिणा आरोग्यसिद्धिर्दृष्टास्य नान्यानुष्ठितकर्मणा वस्तुस्वरूपं स्फुटबोधचक्षुषा स्वेनैव वेद्यं न तु पण्डितेन चन्द्रस्वरूपं निजचक्षुषैव ज्ञातव्यमन्यैरवगम्यते किम् अविद्याकामकर्मादि पाशबन्धं विमोचितुं कः शक्नुयाद्विनात्मानं कल्पकोटिशतैरपि न योगेन न साङ्ख्येन कर्मणा नो न विद्यया ब्रह्मात्मैकत्वबोधेन मोक्षः सिद्ध्यति नान्यथा वीणाया रूपसौन्दर्यं तन्त्रीवादनसौष्ठवं प्रजारञ्जनमात्रं तन्न साम्राज्याय कल्पते वाग्वैखरी शब्दझरी शास्त्रव्याख्यानकौशलं वैदुष्यं विदुषां तद्वद् भुक्तये न तु मुक्तये अविज्ञाते परे तत्त्वे शास्त्राधीतिस्तु निष्फला विज्ञाते विपरे तत्त्वे शास्त्राधीतिस्तु निष्फला शब्दजालं महारण्यं चित्तभ्रमणकारणम् अतः प्रयत्नाज्जातव्यं तत्त्वज्ञातत्वमात्मनः अज्ञानसर्पदष्टस्य ब्रह्मज्ञानौषधं विना किमु वेदैश्च शास्त्रैश्च किमु मन्त्रैः किमौषधैः न गच्छति विना पानं व्याधिरौषधशब्दतः विना परोक्षानुभवं ब्रह्मशब्दैर्न मुच्यते अकृत्वा दृश्यविलय मज्ञात्वा तत्त्वमात्मनः बाह्यशब्दैः कुतो मुक्तिरुक्तिमात्रं फलैर्नृणाम् अकृत्वा शत्रुसंहार मगत्वाखिलभूश्रियं राजाहमिति शब्दान्नो राजा भवितुमर्हति आप्तोक्तिं खननं तथोपरि शिलापाकर्षणं स्वीकृतिं निक्षेपः समपेक्षते न हि बहि शब्दैस्तु निर्गच्छति तद्वद्ब्रह्मविदोपदेशमननध्यानादिभिर्लभ्यते मायाकार्यतिरोहितं स्वममलं तत्त्वं न दुर्युक्तिभिः तस्मात् सर्वप्रयत्नेन भवबन्धविमुक्तये स्वैरेव यत्नः कर्तव्यो रोगादेरिव पण्डितैः यस्त्वयाद्य कृतः प्रश्नो वरीयाञ्शास्त्रविन्मतः सूत्रप्रायो निगूढार्थो ज्ञातव्यश्च मुमुक्षुभिः शृणुष्वावहितो विद्वन् यन्मया समुदीर्यते तदेतच्छ्रवणात् सद्यो भवबन्धाद्विमोक्ष्यसे मोक्षस्य हेतुः प्रथमो निगद्यते वैराग्यमत्यन्तमनित्यवस्तुषु ततः शमश्चापि दमस्तितिक्षा न्यासः प्रसक्ताखिलकर्मणां भृशम् ततः श्रुतिस्तन्मननं सतत्व
ध्यानं चिरं नित्यनिरन्तरं मुनेः ततो विकल्पं परमेत्य विद्वा निहैव निर्वाणसुखं समृच्छति यद्बोद्धव्यं तवेदानी मात्मानात्मविवेचनं तदुच्यते मया सम्यक् श्रुत्वात्मन्यवधारय मज्जास्थिमेदः फलरक्तचर्म त्वगाह्वयैर्धातुभिरेभिरन्वितम् पादोरुवक्षो भुजपृष्ठमस्तकैरङ्गैरुपाङ्गैरुपयुक्तमेतत् अहं ममेति प्रथितं शरीरं मोहास्पदं स्थूलमितीर्यते बुधैः नभो नभस्वद्दहनाम्बुभूमयः सूक्ष्माणि भूतानि भवन्ति तानि परस्परांशैर्मिलितानि भूत्वा स्थूलानि च स्थूलशरीरहेतवः मात्रास्तदीया विषया भवन्ति शब्दादयः पञ्चसुखाय भोक्तुः येषु मूढा विषयेषु बद्धा रागोरुपाशेन सुदुर्दमेन आयान्ति निर्यान्त्यध ऊर्ध्वमुच्चैः स्वकर्मदूतेन जवेन नीताः शब्दादिभिः पञ्चभिरेव पञ्चत्वमापुः स्वगुणेन बद्धाः कुरङ्गमातङ्गपतङ्गमीना भृङ्गाः नरः पञ्चभिरञ्जितः किम् दोषेण तीव्रो विषयः कृष्णसर्पविषादपि विषं निहन्ति भोक्तारं द्रष्टारं चक्षुषाप्ययम् विषयाशा महापाशा द्यो विमुक्तः सुदुस्त्यजात् स एव कल्पते मुक्त्यै नान्यः षट्शास्त्रवेद्यपि आपातवैराग्यवतो मुमुक्षून् भवाब्धिपारं प्रति यातुमुद्यतान् आशाग्रहो मज्जयतेऽन्तराले निगृह्य कण्ठे विनिवर्त्य वेगात् विषयाख्यग्रहो येन सुविरक्त्यासिना हतः न गच्छति भवाम्बोधेः पारं प्रत्यूहवर्जितः विषमविषयमार्गे गच्छतो नच्च बुद्धेः प्रतिपदमभिघातो मृत्युरप्येष सिद्धः हितसुजनगुरूक्त्या गच्छतः स्वस्य युक्त्या प्रभवति फलसिद्धिः सत्यमित्येव विद्धि मोक्षस्य काङ्क्षा यदि वै तवास्ति त्यजाति दूराद् विषयान् विषं यथा पीयूषवत्तोषधया क्षमार्जव प्रशान्तिदान्तिर्भज नित्यमादरात् अनुक्षणं यत् परिहृत्य कृत्य मनाद्य विद्याकृतबन्धमोक्षणं देहः परार्थो यममुष्य पोषणे यः सज्जते स स्वमनेन हन्ति शरीरपोषणार्थी सन् य आत्मानं दिदृक्षते ग्राहं दारुधिया धृत्वा नदीतर्तुं स इच्छति मोह एव महामृत्युर्
मुमुक्षोर्वपुरादिषु मोहो विनिर्जितो येन स मुक्तिपदमर्हति। मोहं जहि महामृत्युं देहदारसुतादिषु यं जित्वा मुनयो यान्ति तद्विष्णोः परमं पदम्। त्वं मांसरुधिरस्नायु मेदो मज्जास्थिसङ्कुलं पूर्णं मूत्रपुरीषाभ्यां स्थूलं निन्द्यमिदं वपुः। पञ्चीकृतेभ्यो भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा समुत्पन्नमिदं स्थूलं भोगायतनमात्मनः अवस्था जागरस्तस्य स्थूलार्थानुभवो यतः। बाह्येन्द्रियैः स्थूलपदार्थसेवां श्रक्चन्दनस्त्र्यादिविचित्ररूपां करोति जीवः स्वयमेतदात्मना तस्मात् प्रशस्तिर्वपुषोऽस्य जागरे। सर्वोऽपि बाह्यः संसारः पुरुषस्य यदाश्रयः विद्धि देहमिदं स्थूलं गृहवद् गृहमेधिनः। स्थूलस्य सम्भव जरामरणानि धर्माः स्थौल्यादयो बहुविधाः शिशुताद्यवस्थाः वर्णाश्रमादिनियमा बहुधा मया स्युः पूजावमानबहुमानमुखाविशेषाः। बुद्धीन्द्रियाणि श्रवणं त्वगक्ष्ये घ्राणं च जिह्वा विषयावबोधनात् वाक्पाणिपादागुदमप्युपस्थं कर्मेन्द्रियाणि प्रवणानि कर्मसु। निगद्यतेऽन्तःकरणं मनोधीरहङ्कृतिश्चित्तमिति स्ववृत्तिभिः मनस्तु सङ्कल्पविकल्पनादिभिर्बुद्धिः पदार्थाध्यवसाय धर्मतः। अत्राभिमानादहमित्यहङ्कृतिः स्वार्थानुसन्धानगुणेन चित्तम्। प्राणापानव्यानोदानसमाना भवत्यसौ प्राणः स्वयमेव वृत्तिभेदाद्विकृतेर्भेदात् सुवर्णसलिलमिव। वागादिपञ्च श्रवणादिपञ्च प्राणादिपञ्चाभ्रमुखाणि पञ्च बुद्ध्याद्यविद्यापि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरमाहुः। इदं शरीरं शृणु सूक्ष्मसंज्ञितं लिङ्गं त्वपञ्चीकृतभूतसम्भवं सवासनं कर्मफलानुभावकं स्वाज्ञानतो नादिरुपाधिरात्मनः। स्वप्नो भवत्यस्य विभक्त्यवस्था स्वमात्रशेषेण विभाति यत्र स्वप्ने तु बुद्धिः स्वयमेव जागृत् कालीननानाविधवासनाभिः। कर्त्रादिभावं प्रतिपद्य राजते यत्नः स्वयं ज्योतिरयं परात्मा। धीमात्रकोपाधिरशेषसाक्षी न लिप्यते तत्कृतकर्मलेपैः। यस्मादसङ्गस्तत एव कर्मभिः न लिप्यते किञ्चिदुपाधिना कृतैः।
सर्वव्यापृतिकरणं लिङ्गमिदं स्याच्चिदात्मनः पुंसः वास्यादिकमिव तक्ष्णास्तेनैवात्मा भवत्यसङ्गोऽयम् अन्धत्वमन्धत्वपटुत्वधर्माः सौगुण्यवैगुण्यवशाद्धिचक्षुषः बाधिर्यमूकत्वमुखास्तथैव श्रोत्रादिधर्मा न तु वेत्तुरात्मनः उच्छ्वास निश्वास विजृम्भणाक्षुत प्रस्पन्दनाद्युत्क्रमणादिकाः क्रियाः प्राणादिकर्माणि वदन्ति तज्ज्याः प्राणस्य धर्मावशनापिपासे अन्तःकरणमेतेषु चक्षुरादिषु वर्ष्मणि अहमित्यभिमानेन तिष्ठत्याभासतेजसा अहङ्कारः स विज्ञेयः कर्ता भोक्ताभिमान्ययम् सत्त्वादिगुणयोगेनावस्थात्रितयमश्नुते विषयाणामानुकूल्ये सुखी दुःखी विपर्यये सुखं दुःखं च तद्धर्म सदानन्दस्य नात्मनः आत्मार्थत्वेन हि प्रेयान् विषयो न स्वतः प्रियः स्वत एव हि सर्वेषामात्मा प्रियतमो यतः तत आत्मा सदानन्दो नास्य दुःखं कदाचन यत्सुषुप्तौ निर्विषय आत्मानन्दोऽनुभूयते श्रुतिः प्रत्यक्षमैतिह्य मनुमानं च जाग्रति अव्यक्तनाम्नी परमेशशक्ति रनाद्य विद्या त्रिगुणात्मिका परा कार्यानुमेया सुधियैव माया यया जगत्सर्वमिदं प्रसूयते सन्नाप्यसन्नाप्युभयात्मिका नो भिन्नाप्यभिन्नाप्युभयात्मिका नो सांगाप्यनंगाप्युभयात्मिका नो महाद्भुता निर्वचनीयरूपा शुद्धाद्वय ब्रह्म विबोधनाश्या सर्पभ्रमो रज्जुविवेकतो वा रजस्तमः सत्त्वमिति प्रसिद्धा गुणास्तदीयाः प्रथितैः स्वकार्यैः विक्षेपशक्तिरजसः क्रियात्मिका यतः प्रवृत्तिः प्रसृता पुराणी रागादयोस्याः प्रभवन्ति नित्यं दुःखादयो ये मनसो विकाराः कामक्रोधो लोभदम्भाभ्यसूया हंकारेर्ष्या मत्सराद्यास्तु घोराः धर्मा एते राजसाः पुंप्रवृत्तिर्यस्मादेतद् तद्रजो बन्धहेतुः एषा वृत्तिर्नाम तमो गुणस्य शक्तिर्यया वस्त्वभासतेऽन्यथा सैषा निदानं पुरुषस्य संश्रितेर्विक्षेपशक्तेः प्रसरस्य हेतुः प्रज्ञावानपि पण्डितोऽपि चतुरोऽप्यत्यन्तसूक्ष्मार्थदृक् व्यालीढ स्तमसा न वेत्ति बहुधा सम्बोधितोऽपि स्फुटम् भ्रान्त्यारोपितमेव साधुकलय त्यालम्बते तद्गुणान् हन्तासौ प्रबला दुरन्ततमसः शक्तिर्महत्या वृत्तिः
अभावना वा विपरीत भावना संभावना विप्रतिपत्तिरस्याः संसर्गयुक्तं न विमुञ्चति ध्रुवं विक्षेपशक्तिः क्षपयत्यजस्रम् अज्ञानमालस्य जडत्वनिद्रा प्रमादमूढत्वमुखास्तमो गुणाः एतैः प्रयुक्तो न हि वेत्ति किञ्चित् निद्रालुवस्तम्भवदेव तिष्ठति सत्त्वं विशुद्धं जलवत्तथापि ताभ्यां मिलित्वा शरणाय कल्पते यत्रात्मबिम्बः प्रतिबिम्बितः सन् प्रकाशयत्यर्क इवाखिलं जडम् मिश्रस्य सत्त्वस्य भवन्ति धर्मा स्वमानिताद्या नियमायमाद्याः श्रद्धा च भक्तिश्च मुमुक्षुता च दैवी च सम्पत्तिरसन्निवृत्तिः विशुद्धसत्त्वस्य गुणाः प्रसादः स्वात्मानुभूतिः परमा प्रशान्तिः तृप्तिः प्रहर्षः परमात्मनिष्ठा यया सदानन्दरसं समृच्छति अव्यक्तमेतत्त्रिगुणैर्निरुक्तं तत्कारणं नाम शरीरमात्मनः सुषुप्तिरेतस्य विभक्त्यवस्था प्रलीन सर्वेन्द्रियबुद्धिवृत्तिः सर्वप्रकारप्रमतिप्रशान्तिर्बीजात्मनावस्थितिरेव बुद्धेः सुषुप्तिरत्रास्य किल प्रतीतिः किञ्चिन्न वेद्मीति जगत्प्रसिद्धेः देहेन्द्रियप्राणमनोहमादयः सर्वे विकारा विषयाः सुखादयः व्योमादिभूतान्यखिलं च विश्वमव्यक्तपर्यन्तमिदं ह्यनात्मा मायाकार्यं सर्वं महदादिदेहपर्यन्तम् असदिदमनात्मतत्त्वं विद्धि त्वं मरुमरीचिकाकल्पम् अथ ते सम्प्रवक्ष्यामि स्वरूपं परमात्मनः यद्विज्ञाय नरो बन्धान्मुक्तः कैवल्यमश्नुते अस्ति कश्चित् स्वयं नित्यामहं प्रत्ययलम्बनः अवस्थात्रयसाक्षी सन् पञ्चकोशविलक्षणः यो विजानाति सकलं जागृत्स्वप्नसुषुप्तिषु बुद्धितद्वृत्तिसद्भावमभावमहमित्ययम् यः पश्यति स्वयं सर्वं यं न व्याप्नोति किञ्चन यश्चेतयति बुद्ध्यादि न तद्यं चेतयत्ययम् येन विश्वमिदं व्याप्तं यं न व्याप्नोति किञ्चन अभारूपमिदं सर्वं यं भान्तमनुभात्ययम् यस्य सन्निधिमात्रेण देहेन्द्रियमनोधियः विषयेषु स्वकीयेषु वर्तन्ते प्रेरिता इव अहङ्कारादिदेहान्ता विषयाश्च सुखादयः वेद्यन्ते घटवद्येन नित्यबोधस्वरूपिणा एषोऽन्तरात्मा पुरुषः पुराणो निरन्तराखण्डसुखानुभूतिः
सदैकरूपः प्रतिबोधमात्रो येनेषिता बागसवश्चरन्ति। अत्रैव सत्त्वात्मनिधि गुहाया मव्याकृताकाश उरुः प्रकाशः आकाश उच्चैरविवत् प्रकाशते स्वतेजसा विश्वमिदं प्रकाशयन् ज्ञाता मनोहङ्कृतिविक्रियाणां देहेन्द्रियप्राणकृतक्रियाणाम् अयोग्निवत्ताननुवर्तमानो न चेष्टते नो विकरोति किञ्चन न जायते नो म्रियते न वर्धते न क्षीयते नो विकरोति नित्यः विलीयमानेऽपि वपुष्यमुस्मिन् न लीयते कुम्भ इवाम्बरं स्वयम् प्रकृतिविकृतिभिन्नः शुद्धबोधस्वभावः सदसदिदमशेषं भासयन् निर्विशेषः विलसति परमात्मा जागृतादिष्वस्था स्वहमहमिति साक्षात् साक्षिरूपेण बुद्धेः नियमितमनसा मुं त्वं स्वमात्मानमात्मान्ययमहमिति साक्षात् विद्धि बुद्धिप्रसादात् जनिमरणतरङ्गापार संसारसिन्धो प्रतरभवकृतार्धो ब्रह्मरूपेण संस्थः अत्र नात्मन्यहमिति मतिर्बन्ध एषोऽस्य पुंसः अत्रानात्मन्यहमिति मतिर्बन्ध एषोऽस्य पुंसः प्राप्तो ज्ञानाज्जननमरण क्लेशसन्तापहेतुः येनैवायं बपुरिदमसत् सत्यमित्यात्मबुद्ध्या पुष्यत्युक्षत्यवधि विषयैस्तन्तुभिः कोशकृत्वद् अतस्मिंस्तद्बुद्धिः प्रभवति विमूढस्य तमसा विवेकामावाद्वै स्फुरति भुजगे रज्जुधिषणा ततो नर्धभ्रातो निबदति समादातुरधिकस्ततो यो सद्ग्राहः स हि भवति बन्धः शृणु सखे अखण्डनित्याद्वयबोधशक्त्या स्फुरन्तमात्मानमनन्तवैभवम् समावृणोत्यावृतिशक्तिरेषा तमोमयी राहुरिवार्कबिम्बम् तिरोभूते स्वात्मन्यमलतरतेजोवति पुमा ननात्मानं मोहा दहमिति शरीरं कलयति ततः कामक्रोधप्रभृतिभिरमुं वन्धकगुणैः परं विक्षेपाख्या रजस उरुशक्तिर्व्यथयति महामोहग्राहग्रसनगलितात्मावगमनो धियो नानावस्थाः स्वयमभिनयंस्तद्गुणतया अपारे संसारे विषयविषपूरे जलनिधौ
निमज्योन्मज्जायं भ्रमति कुमतिः कुत्सितगतिः भानुप्रभा सञ्जनिताभ्रपङ्क्तिर्भानुं तिरोधाय यथा विजृम्भते आत्मोदिताहङ्कृतिरात्मतत्त्वं तथा तिरोधाय विजृम्भते स्वयम् कवलितदिननाथे दुर्दिने सान्द्रमेघैर्व्यथयति हिमझञ्झा वायुरुग्रो यथैतान् अविरततमसात्मन्यावृते मूढबुद्धिं क्षपयति बहुदुःखैस्तीव्र विक्षेपशक्तिः एताभ्यामेव शक्तिभ्यां बन्धः पुंसः समागतः याभ्यां विमोहितो देहं मत्वात्मानं भ्रमत्ययम् बीजं संश्रितिभूमिजस्य दुतमो देहात्मधीरङ्कुरो रागः पल्लवमम्बुकर्म तु वपुः स्कन्धोऽसवः शाखिकाः अग्राणीन्द्रियसङ्हतिश्च विषयाः पुष्णाति दुःखं फलं नानाकर्मसमुद्भवं बहुविधं भोक्तात्र जीवः खगः अज्ञानमूलो यमनात्मबन्धो नैसर्गिको नादिरनन्त ईरितः जन्माप्ययव्याधिजरादिदुःख प्रवाहतापं जनयत्यमुष्य नास्त्रैर्न शस्त्रैरनिलेन वह्निना छेत्तुं न शक्यो न च कर्मकोटिभिः विवेकविज्ञानमहासिना विना धातुः प्रसादेन शितेन मञ्जुना श्रुतिप्रमाणैकमतेः स्वधर्म निष्ठातयैवात्मविशुद्धिरस्य विशुद्धबुद्धेः परमात्मवेदनौ तेनैव संसारसमूलनाशः कोशैरन्नमयाद्यैः पञ्चभिरात्मानसंवृतो भाति निजशक्तिसमुत्पन्नैः शैवलपटलैरिवाम्बुवापीस्थम् तच्छैवालापनये सम्यक् सलिलं प्रतीयते शुद्धं तृष्णासन्तापहरं सद्यः सौख्यप्रदं परं पुंसः पञ्चानामपि कोशानामपवादे विभात्ययं शुद्धः नित्यानन्दैकरसः प्रत्यगरूपः परः स्वयं ज्योतिः आत्मानात्मविवेकः कर्तव्यो बन्धमुक्तये विदुषा तेनैवानन्दी भवति स्वं विज्ञाय सच्चिदानन्दम् मुञ्जादिशीकामिव दृश्यवर्गात् प्रत्यञ्चमात्मानमसङ्गमक्रियम् विविच्य तत्र प्रविलाप्य सर्वं तदात्मना तिष्ठति यः स मुक्तः देहोऽयमन्नभवनोऽन्नमयस्तु कोशो
यन्नेन जीवति विनश्यति तद्विहीनः त्वक्चर्ममांसरुधिरास्ति पुरीशराशिर्नायं स्वयं भवितुमर्हति नित्यशुद्धः पूर्वं जनेरपि मृतेरथनायमस्ति जातक्षणक्षणगुणो नियतस्वभावः नैको जडश्च घटवत् परिदृश्यमानः स्वात्मा कथं भवति भावविकारवेत्ता पाणिपादादिमान् देहो नात्मा व्यङ्गे विजीवनात् तत्तच्छक्तेरनाशाच्च न नियम्यो नियामकः हेतु तद्धर्म तत्कर्म तदवस्थादिसाक्षिणः सत एव स्वतः सिद्धं तद्वैलक्षण्यमात्मनः शल्यराशिर्मांसलिप्तो मलपूर्णोऽतिकश्मलः कथं भवेदयं वेत्ता स्वयमेतद्विलक्षणः त्वङ्मांसमेदोऽस्ति पुरीशराशा बहं मतिं मूढजनः करोति विलक्षणं वेत्ति विचारशीलो निजस्वरूपं परमार्थभूतम् देहोऽहमित्येव जडस्य बुद्धिर्देहे च जीवः विदुषस्त्वहं धीः विवेकविज्ञानवतो महात्मनो ब्रह्माहमित्येव मतिः सदात्मनि अत्रात्मबुद्धिं त्यज मूढबुद्धे त्वङ्मांसमेदोऽस्ति पुरीशराशौ सर्वात्मनि ब्रह्मणि निर्विकल्पे कुरुष्व शान्तिं परमां भजस्व देहेन्द्रियादावसति भ्रमोदितां विद्वानहं तान जहाति यावत् तावन्न तस्यास्ति विमुक्तिवार्ता प्यस्त्वेष वेदान्तनयान्तदर्शी छाया शरीरे प्रतिबिम्बगात्रे यत्स्वप्नदेहे हृदि कल्पिताङ्गे यथात्मबुद्धिस्तव नास्ति काचित् जीवच्छरीरे च तथैव मास्तु देहात्मधीरेव नृणाम सद्धियाम् जन्मादिदुःख प्रभवस्य बीजम् यतस्ततस्त्वं जहितां प्रयत्नात् त्यक्ते तु चित्तेन पुनर्भवाशा कर्मेन्द्रियैः पञ्चभिरञ्चितोऽयं प्राणो भवेत् प्राणमयस्तु कोशः येनात्मवानन्नमयोऽनुपूर्णः प्रवर्तते सौ सकलः क्रियासु नैवात्मापि प्राणमयो वायुविकारो गन्ता गन्ता वायुवदन्तर्बहिरेषः यस्मात् किञ्चित् क्वापि न वेत्तिष्ठमनिष्टं स्वं वान्यं वा किञ्चन नित्यं परतन्त्रः ज्ञानेन्द्रियाणि च मनश्च मनोमय स्यात् कोशो ममाहमिति वस्तु विकल्पहेतुः संज्ञादिभेदकलना कलितो वलीयान् स्तत्पूर्वकोशमनुपूर्य विजृम्भते यः पञ्चेन्द्रियैः पञ्चभिरेव होत्रिभिः प्रचीयमानो विषयाज्यधारया
जाज्वल्यमानो बहुवासनेन्धनैर्मनोमयोऽग्निर्दहति प्रपञ्चम् नैहस्त्यविद्या मनसोऽतिरिक्ता मनो ह्यविद्या भवबन्धहेतुः तस्मिन् विनष्टे सकलं विनष्टं विजृम्भते यत् सकलं विजृम्भते नैहस्त्यविद्या मनसोऽतिरिक्ता मनो ह्यविद्या भवबन्धहेतुः तस्मिन् विनष्टे सकलं विनष्टं विजृम्भतेऽस्मिन् सकलं विजृम्भते स्वप्नेऽर्थशून्ये सृजति स्वशक्त्या भोक्त्रादिविश्वं मन एव सर्वं तथैव जाग्रत्यपि नो विशेषस्तत्सर्वमेतन् मनसो विजृम्भणम् सुषुप्तिकाले मनसि प्रलीने नैवास्ति किञ्चित् सकलप्रसिद्धेः अतो मनः कल्पित एव पुंसः संसार एतस्य न वस्तुतोऽस्ति वायुना नीयते मेघः पुनस्तेनैव लीयते मनसा कल्पते बन्धो मोक्षस्तेनैव कल्प्यते देहादि सर्वविषये परिकल्प्य रागं बध्नाति तेन पुरुषं पशुवद्गुणेन वैरस्यमत्र विषवत् सुविधाय पश्चाद् एनं विमोचयति तन्मन एव बन्धात् तस्मान्मनः कारणमस्य जन्तोर्बन्धस्य मोक्षस्य च वा विधाने बन्धस्य हेतुर्मलिनं रजोगुणैर्मोक्षस्य शुद्धं विरजस्तमस्कम् विवेकवैराग्यगुणातिरेकात् शुद्धत्वमासाद्य मनोविमुक्त्यै भवत्यतो बुद्धिमतो मुमुक्षो स्ताभ्यां दृढाभ्यां भवितव्यमग्रे मनो नाम महाव्याघ्रो विषयारण्यभूमिषु चरत्यत्र न गच्छन्तु साधवो ये मुमुक्षवः मनः प्रसूते विषयानशेषान् स्थूलात्मना सूक्ष्मतया च भोक्तुः शरीरवर्णाश्रमजातिभेदान् गुणक्रिया हेतुफलानि नित्यम् असङ्गचिद्रूपममुं विमोह्य देहेन्द्रियप्राणगुणैर्निबध्य अहं ममेति भ्रमयत्यजस्रं मनः स्वकृत्येषु फलोपभुक्तिषु अध्यासदोषात् पुरुषस्य संश्रितिरध्यासबन्धस्त्वमुनैव कल्पितः रजस्तमो दोषवतो विवेकिनो जन्मादिदुःखस्य निदानमेतत् अतः प्राहुर्मनो विद्यां पण्डितास्तत्त्वदर्शिनः येनैव भ्राम्यते विश्वं वायुनेवाभ्रमण्डलम् तन्मनः शोधनं कार्यं प्रयत्नेन मुमुक्षुणा विशुद्धे सति चैतस्मिन् मुक्तिः करफलायते
मोक्षैकशक्त्या विषयेषु रागं निर्मूल्य सन्न्यस्य च सर्वकर्म सच्छ्रद्धया यः श्रवणादिनिष्ठो रजः स्वभावं सधुनोति बुद्धेः मनोमयो नापि भवेत् परात्मा याद्यन्तवत्वात् परिणामी भावात् दुःखात्मकत्वाद् विषयत्वहेतोर्दृष्टा हि दृश्यात्मतया न दृष्टः बुद्धिर्बुद्धीन्द्रियैः सार्धं संवृतिः कर्तृलक्षणः विज्ञानमयकोशस्यात् पुंसः संसारकारणम् अनुव्रजच्चित् प्रतिबिम्बशक्तिर्विज्ञानसंज्ञः प्रकृतेर्विकारः ज्ञानक्रियावानहमित्यजस्रं देहेन्द्रियादिष्वभिमन्यते वृषम् अनादिकालोऽयमहं स्वभावो जीवः समस्तव्यवहारवोढा करोति कर्माण्यनुपूर्ववासनः पुण्यान्यपुण्यानि च तत्फलानि भुङ्क्ते विचित्रास्वपि योनिषु व्रजन् नायाति निर्यात्यध ऊर्ध्वमेषः अस्यैव विज्ञानमयस्य जागृत् स्वप्नाद्यवस्थाः सुखदुःखभोगः देहादिनिष्ठाश्रमधर्मकर्म गुणाभिमानः सततं ममेति विज्ञानकोशोऽयमतिप्रकाशः प्रकृष्टसान्निध्यवशात् परात्मनः अतो भवत्येष उपाधिरस्य यदात्मधिः संसरति भ्रमेण योऽयं विज्ञानमयः प्राणेषु हृदि स्फुरत् स्वयं ज्योतिः कूटस्थः सन्नात्मा कर्ता भोक्ता भवत्युपाधिस्थः स्वयं परिच्छेदमुपेत्य बुद्धेस्तादात्म्यदोषेण परं मृषात्मनः सर्वात्मक सन्नपि वीक्षते स्वयं स्वतः पृथक्त्वेन मृदो घटानिव उपाधिसम्बन्धवशात् परात्मा प्युपाधि धर्माननुभाति तद्गुणः अयो विकारानविकारवह्निवत् सदैकरूपोऽपि परः स्वभावात् शिष्य उवाच भ्रमेणाप्यन्यथा वास्तु जीवभावः परात्मनः तदुपाधेरनादित्वान्नादेर्नाश इष्यते अतोऽस्य जीवभावोऽपि नित्यो भवति संश्रितिः न निवर्तेत तन्मोक्षः कथं मे श्रीगुरो वद। श्रीगुरुर्वाच सम्यक् पृष्टं त्वया विद्वन् सावधानेन तच्छृणु प्रामाणिकेन भवति भ्रान्त्या मोहितकल्पना भ्रान्तिं विना त्वसङ्गस्य निष्क्रियस्य निराकृतेः न घटेतार्थसम्बन्धो नभसो नीलतादिवत्। स्वस्य दृष्टुर्निर्गुणस्य क्रियस्य
प्रत्यग्बोधानन्दरूपस्य बुद्धेः भ्रान्त्या प्राप्तो जीवभावो न सत्यो मोहापाये नास्त्यवस्तु स्वभावात्। यावद्भ्रान्तिस्तावदेवास्य सत्ता मिथ्या ज्ञानोज्जृम्भितस्य प्रमादात्। रज्ज्वां सर्पो भ्रान्तिकालीन एव भ्रान्तेर्नाशे नैव सर्पोऽस्ति तद्वत्। अनादित्वमविद्यायाः कार्यस्यापि तथेष्यते उत्पन्नायां दुविद्याया मा विद्यकमनाद्यपि। प्रबोधे स्वप्नवत् सर्वं सह मूलं विनश्यति अनाद्यपीदं नो नित्यं प्रागभाव इव स्फुटम्। प्रबोधे स्वप्नवत् सर्वं सह मूलं विनश्यति अनाद्यपीदं नो नित्यं प्रागभाव इव स्फुटम्। अनादेरपि विध्वंसः प्रागभावस्य वीक्षितः यद्बुद्ध्युपाधिसम्बन्धात् परिकल्पितमात्मनि। जीवत्वं न ततोऽन्यत्तु स्वरूपेण विलक्षणं सम्बन्धः स्वात्मनो बुद्ध्या मिथ्याज्ञानपुरस्सरः। विनिवृत्तिर्भवेत् तस्य सम्यग्ज्ञानेन नान्यथा ब्रह्मात्मैकत्वविज्ञानं सम्यग्ज्ञानं श्रुतेर्मतम्। तदात्मानात्मनोः सम्यक् विवेकेनैव सिद्ध्यति ततो विवेकः कर्तव्यः प्रत्यगात्मा सदात्मनोः। जलं पङ्कवदस्पष्टं पङ्कापाये जलं स्फुटं यथा भाति तथात्मापि दोषाभावे स्फुटप्रभः। असन्निवृत्तौ तु सदात्मनः स्फुट प्रतीतिरेतस्य भवेत् प्रतीचः। ततो निरासः करणीय एव सदात्मनः साध्वहमादिवस्तुनः। अतो नायं परात्मा स्याद् विज्ञानमयशब्दभाक् विकारित्वाज्जडत्वाच्च परिच्छिन्नत्वहेतुतः। दृश्यत्वाद्व्यभिचारित्वान्नानित्यो नित्य इष्यते। आनन्दप्रतिबिम्बचुम्बिततनुर्वृत्तिस्तमोजृम्भिता स्यादानन्दमयप्रियादिगुणगः स्वेष्टार्थलाभोदयः। पुण्यस्यानुभवे विभाति कृतिना मानन्दरूपः स्वयं भूत्वानन्दति यत्र साधुतनुभृन् मात्रः प्रयत्नं विना। आनन्दमयकोशस्य सुषुप्तौ स्फूर्तिरुत्कटा स्वप्नजागरयोरीश दिष्टसन्दर्शनादिना। नैवायमानन्दमयः परात्मा सोपाधिगत्वात् प्रकृतेर्विकारात् कार्यत्वहेतोः सुकृतक्रियाया विकारसङ्घातसमाहितत्वात्। पञ्चानामपि कोशानां निषेधे युक्तितः कृते तन्निषेधावधिः साक्षी बोधरूपो वशिष्यते। योऽयमात्मा स्वयं ज्योतिः पञ्चकोशविलक्षणः अवस्थात्रयसाक्षी सन्निर्विकारो निरञ्जनः। सदानन्दः स विज्ञेयः
स्वात्मत्वेन विपश्चिता। शिष्य उवाच मिथ्यात्वेन निषिद्धेषु कोशेष्वेतेषु पञ्चसु सर्वाभावं विना किञ्चिन्न पश्याम्यत्र हे गुरो। विज्ञेयं किमु वस्त्वस्ति स्वात्मनात्र विपश्चिता। श्रीगुरुरुवाच सत्यमुक्तं त्वया विद्वन् निपुणोऽसि विचारणे। अहमादिविकारास्ते तदभावोऽयमप्यथ। सर्वे येनानुभूयन्ते यस्वयं नानुभूयते तमात्मानं वेदितारं विद्धि बुद्ध्या सुसूक्ष्मया। तत्साक्षिकं भवेत् तत्तत् यद्यद्येनानुभूयते कस्याप्यननुभूतार्थे साक्षित्वं नोपयुज्यते। असौ स्वसाक्षिको भावो यतः स्वेनानुभूयते अतः परं स्वयं साक्षात् प्रत्यगात्मा न चेतरः। जागृत्स्वप्नसुषुप्तिषु स्फुटतरं योऽसौ समुज्जृम्भते प्रत्यगरूपतया सदाहमहमित्यन्तः स्फुरन्नेकधा। नानाकारविकारभाजिन इवान् पश्यन्नहं धीमुखान् नित्यानन्दचिदात्मना स्फुरदितं विद्धि स्वमेतं हृदि। घटोदके बिम्बितमर्कबिम्ब मालोक्य मूढो रविमेव मन्यते तथा चिदाभासमुपाधिसंस्थं भ्रान्त्याहमित्येव जडोऽभिमन्यते। घटं जलं तद्गतमर्कबिम्बं विहाय सर्वं दिवि वीक्ष्यतेऽर्कः तटस्थितस्तत्रितया बभासकः स्वयं प्रकाशो विदुषा यथा तथा। देहं धियं चित्प्रतिबिम्बमेतं विसृज्य बुद्धौ निहितं गुहायां दृष्टारमात्मानमखण्डबोधं सर्वं प्रकाशं सदसद्विलक्षणम्। नित्यं विभुं सर्वगतं सुसूक्ष्ममन्तर्बहिः शून्यमनन्यमात्मनः विज्ञाय सम्यग् निजरूपमेतत् पुमान् विपाप्मा विरजाभिमृत्युः। विशोक आनन्दघनो विपश्चित् स्वयं कुतश्चिन्न बिभेति कश्चित्। नान्योऽस्ति बन्धा भवबन्धमुक्तेर्विना स्वतत्त्वावगमं मुमुक्षोः। ब्रह्माभिन्नत्वविज्ञानं भवमोक्षस्य कारणं येनाद्वितीयमानन्दं ब्रह्म सम्पद्यते बुधः। ब्रह्मभूतस्तु संश्रित्यै विद्वान्नावर्तते पुनः विज्ञातव्यमतः सम्यक् ब्रह्माभिन्नत्वमात्मनः। सत्यं ज्ञानमनन्तं ब्रह्मविशुद्धं परं स्वतः सिद्धं नित्यानन्दैकरसं प्रत्यगभिन्नं निरन्तरं जयति। सदिदं परमाद्वैतं स्वस्मादन्यस्य वस्तुनो भावात् नैहन्यदस्ति किञ्चित्
सम्यक् परतत्त्वबोधसुदशायाम् यदिदं सकलं विश्वं नानारूपं प्रतीतमज्ञानात् तत्सर्वं ब्रह्मैव प्रत्यस्ताशेषभावना दोषम् मृत्कार्यभूतोऽपि मृदो न भिन्नः कुम्भास्ति सर्वत्र तु मृत्स्वरूपात् न कुम्भरूपं पृथिगस्ति कुम्भा कुतो मृषा कल्पितनाममात्रः केनापि मृद्भिन्नतया स्वरूपं घटस्य सन्दर्शयितुं न शक्यते अतो घटः कल्पित एव मोहान् मृदेव सत्यं परमार्थभूतम् सद्ब्रह्मकार्यं सकलं सदेव सन्मात्रमेतन्न ततोऽन्यदस्ति अस्तीति यो भक्ति न तस्य मोहो विनिर्गतो निद्रितवत् प्रजल्पः ब्रह्मैवेदं विश्वमित्येव वाणी श्रौती ब्रूते थर्वनिष्ठा वरिष्ठा तस्मात् सर्वं ब्रह्ममात्रं हि विश्वं नाधिष्ठानाद्भिन्नतारोपितस्य सत्यं यदि स्याज्जगदेतदात्मनो नन्तत्वहानिर्निगमाप्रमाणता असत्यवादित्वमपीषु तु स्यान्नैतत्त्रयं साधु हितं महात्मनाम् ईश्वरो वस्तुतत्त्वज्ञो न चाहं तेष्वस्थितः न च मत्स्थानि भूतानीत्येवमेव व्यचीकथत् यदि सत्यं भवेद् विश्वं सुषुप्तावुपलभ्यताम् यन्नोपलभ्यते किञ्चिदतो सत् स्वप्नवन्मृषा अतः पृथङ् नास्ति जगत्परात्मनः पृथक् प्रतीतिस्तु मृषा गुणादिवत् आरोपितस्यास्ति किमर्थवत्ताधिष्ठानमाभाति तथा भ्रमेण भ्रान्तस्य यद्यद्भ्रमतः प्रतीतं ब्रह्मैव तत्तत् रजतं हि शुक्तिः इदन्तया ब्रह्म सदैव रूप्यते त्वारोपितं ब्रह्मणि नाममात्रम् अतः परं ब्रह्म सदद्वितीयं विशुद्धविज्ञानघनं निरञ्जनं प्रशान्तमाद्यन्तविहीनमक्रियं निरन्तरानन्दरसस्वरूपम् निरस्तमायाकृतसर्वभेदं नित्यं ध्रुवं निष्कलमप्रमेयम् अरूपमव्यक्तमनाख्यमव्ययं ज्योतिः स्वयं किञ्चिदिदं चकास्ति ज्ञातृज्ञानज्ञेयशून्यमनन्तं निर्विकल्पकं केवलाखण्डचिन्मात्रं परं तत्त्वं विदुर्बुधाः अहेयमनुपादेयं मनोवाचामगोचरम् अप्रमेयमनाद्यन्तं ब्रह्मपूर्णं महन्महः तत्त्वं पदाभ्यामभिधीयमानयोर्ब्रह्मात्मनोः शोधितयोर्यदीत्थं श्रुत्यातयोस्तत्त्वमसीति सम्यग् एकत्वमेव
प्रतिपाद्यते मुहुः ऐक्यं तयोर्लक्षितयोर्न वाच्ययोः निगद्यते योऽन्य ऐक्यं तयोर्लक्षितयोर्न वाच्ययोर्निगद्यतेऽन्योन्यविरुद्धधर्मिणोः सद्योतभान्वोरिवराजभृत्ययोः कूपाम्बुराश्योः परमाणुमेर्वोः तयोर्विरोधोऽयमुपाधिकल्पितो न वास्तवः कश्चिदुपाधिरेषः ईशस्य माया महदादिकारणं जीवस्य कार्यं शृणु पञ्चकोशाः एतावुपाधि परजीवयोस्तयोः सम्यङ् निराशेन परो न जीवः राज्यं नरेन्द्रस्य भटस्य खेटका स्तयोरपोहेन भटो न राजा अथादादेश इति श्रुतिस्वयं निषेधति ब्रह्मणि कल्पितं द्वयं श्रुतिप्रमाणानुगृहीतयुक्त्या तयोर्निरासः करणीय एवं नेदं कल्पितत्वान्न सत्यं रज्जौ दृष्टव्यालवत् स्वप्नवच्च इत्थं दृश्यं साधुयुक्त्या ज्ञेयः पश्चादेकभावस्तयोर्यः ततस्तु तौ लक्षणया सुलक्ष्यौ तयोरखण्डैकरसत्त्वसिद्धये नालं जहत्या न तथा जहत्या किं तु भयार्थैकतयैव भाव्यम् सदेव दत्तोऽयमितीह चैकता विरुद्धधर्मांशमपास्य कथ्यते यथा तथा तत्त्वमसीति वाक्ये विरुद्धधर्मानुभयत्र हित्वा संलक्ष्य चिन्मात्रतया सदात्मनो रखण्डभावः परिचीयते बुधैः एवं महावाक्यशतेन कथ्यते ब्रह्मात्मनोरैक्यमखण्डभावः अस्थूलमित्येतदसन्निरस्य सिद्धं स्वतो व्योमवदप्रतर्क्यम् अतो मृषा मात्रमिदं प्रतीतं जहीहि यत्स्वात्मतया गृहीतम् ब्रह्माहमित्येव विशुद्धबुद्ध्या विद्धि स्वमात्मानमखण्डबोधम् मृत्कार्यं सकलं घटादिसततं मृन्मात्रमेवाभितस्तद्वद् सज्जनितं सदात्मकमिदं सन्मात्रमेवाखिलम् यस्मान्नास्ति सतः परं किमपि तत् सत्यं स आत्मा स्वयं तस्मात्तत्त्वमसि प्रशान्तममलं ब्रह्माद्वयं यत्परम् निद्राकल्पितदेशकालविषयज्ञात्रादि सर्वं यथा मिथ्या तद्वदिहापि जाग्रति जगत् स्वाज्ञानकार्यत्वतः यस्मादेवमिदं शरीरकरणः प्राणाहमाद्यप्यसात् तस्मात्तत्त्वमसि प्रशान्तममलं ब्रह्माद्वयं यत्परम् जातिनीतिकुलगोत्रदूरगं नामरूपगुणदोषवर्जितं देशकालविषयातिवर्ति यद्
ब्रह्मतत्त्वमसि भावयात्मनि यत्परं सकलवागगोचरं गोचरं विमलबोधचक्षुषः शुद्धचिद्घनमनादिवस्तु यत् ब्रह्मतत्त्वमसि भावयात्मनि षड्भिरोर्मिभिरयोगियोगिहृत् भावितं न करणैर्विभावितं बुद्ध्यवेद्यमनवद्यभूति यद् ब्रह्मतत्त्वमसि भावयात्मनि भ्रान्तिकल्पितजगत्कलाश्रयं स्वाश्रयं च सदसद्विलक्षणं निष्कलं निरुपमानमृद्धिमत् ब्रह्मतत्त्वमसि भावयात्मनि जन्मवृद्धिपरिणत्यपक्षया व्याधिनाशनविहीनमव्ययं विश्वसृष्ट्यवनघातकारणं ब्रह्मतत्त्वमसि भावयात्मनि हस्तभेदमनपास्तलक्षणं निस्तरङ्गजलराशिनिश्चलं नित्यमुक्तमविभक्तमूर्ति यद् ब्रह्मतत्त्वमसि भावयात्मनि एकमेव सदनेककारणं कारणान्तरनिरासकारणं कार्यकारणविलक्षणं स्वयं ब्रह्मतत्त्वमसि भावयात्मनि निर्विकल्पकमनल्पमक्षरं यत्क्षराक्षरविलक्षणं परं नित्यमव्ययसुखं निरञ्जनं ब्रह्मतत्त्वमसि भावयात्मनि यद्विभाति सदनेकदा भ्रमान्नामरूपगुणविक्रियात्मना हेमवत् स्वयमविक्रियं सदा ब्रह्मतत्त्वमसि भावयात्मनि यच्चकास्त्यनपरं परात् परं प्रत्यगेकरसमात्मलक्षणं सत्यचित्सुखमनन्तमव्ययं ब्रह्मतत्त्वमसि भावयात्मनि उक्तमर्थमिममात्मनि स्वयं भावय प्रथितयुक्तिभिर्धिया संशयादिरहितं कराम्बुवत्तेन तत्त्वनिगमो भविष्यति स्वम्बोधमात्रं परिशुद्धतत्त्वं विज्ञाय संघे नृपवत्ससैन्ये तदात्मनैवात्मनि सर्वदा स्थितो विलापय ब्रह्मणि दृश्यजातम् बुद्धौ गुहायां सदसद्विलक्षणं ब्रह्मास्ति सत्यं परमद्वितीयं तदात्मना योऽत्र वसेद्गुहायां पुनर्न तस्याङ्गगुहाप्रवेशः ज्ञाते वस्तुन्यपि बलवती वासना नादिरेषा कर्ता भोक्ताप्यहमिति दृढा यास्य संसारहेतुः प्रत्यग्दृष्ट्यात्मनि निवसदा सापनेया प्रयत्नान् मुक्तिं प्राहुस्तदिह मुनयो वासनातानवं यत् अहं ममेति यो भावो देहाक्षादावनात्मनि अध्यासोऽयं निरस्तव्यो विदुषा स्वात्मनिष्ठया ज्ञात्वा स्वं प्रत्यगात्मानो बुद्धि तद्वृत्तिसाक्षिणो सोऽहमित्येव सद्वृत्त्या नात्मन्यात्ममतिं जहि लोकानुवर्तनं त्यक्त्वा देहानुवर्तनं शास्त्रानुवर्तनं त्यक्त्वा स्वाध्यासापनयं कुरु लोकवासनया जन्तोः शास्त्रवासनयापि च देहवासनया ज्ञानं यथावन्नैव जायते
संसारकारागृहमोक्षमिच्छो रयोमयं पादनिबद्धशृङ्खलम् वदन्ति तज्ज्याः पटुवासनात्रयं योऽस्माद्विमुक्तः समुपैति मुक्तिम् जलादिसम्पर्कवशात् प्रभूता दुर्गन्धधूता गरुदिव्यवासना सङ्घर्षणेनैव विभाति सम्यग् विधूयमाने सति बाह्यगन्धे अन्तःश्रितानन्तदुरन्तवासना धूलीविलिप्ता परमात्मवासना प्रज्ञातिसङ्घर्षणतो विशुद्धा प्रतीयते चन्दनगन्धवत् स्फुटा।